बला बले मादिष्टे त्वं मातुर्गे गर्वमावः अन्यासां बलमाश्रित्य युज्यसे यातिमानिनी श्रीं ह्रीं श्रीं ॐ स्वाहा ॐ श्रीं ह्रीं श्रीं देव्योवाचा श्रीं ह्रीं श्रीं ॐ स्वाहा ॐ श्रीं ह्रीं श्रीं एकैवाहं जगत्यत्र द्वितीया काममापरा तस्यधातुश्चमय्ये विशन्त्योमद्विभूतयः श्रीं ह्रीं श्रीं ॐ स्वाहा ॐ श्रीं ह्रीं श्रीं ततः समस्तास्तादेव्यो ब्रह्माणे प्रभालयं तस्या देव्यास्तनौ जग्मुरैकैवासीत्तराम्बिका श्रीं ह्रीं श्रीं ॐ स्वाहा ॐ श्रीं ह्रीं श्रीं देव्युवाचा श्रीं ह्रीं श्रीं ॐ स्वाहा ॐ श्रीं ह्रीं श्रीं अहं विभूत्या बहुभिर्वैर्यदास्थिता तत्संहृतममयैक्यैव दुःखाम्यादौ स्थिरो भव श्रीं ह्रीं श्रीं ॐ स्वाहा ॐ श्रीं ह्रीं श्रीं ऋषरवाचा श्रीं ह्रीं श्रीं ॐ स्वाहा ॐ श्रीं ह्रीं श्रीं ततः प्रवपदे युद्धं देव्या शुम्भस्य दोभयोः पश्यतां सर्वदेवानामसुराणां च दारुणो ॐ श्रीं ह्रीं श्रीं ॐ स्वाहा ॐ श्रीं ह्रीं श्रीं शरवर्षैः शतैस्तस्त्रैस्तदास्त्रैश्चैव दारुणैः तयोः युद्धमभूद्धो यः सर्वलोकभयङ्करो श्रीं ह्रीं श्रीं ॐ स्वाहा ॐ श्रीं ह्रीं श्रीं दिव्यान्यस्त्राणि सदोवृदेयान्यथामृगा भवन्यकानि दैत्ये त्रस्तत्प्रतीघातकर्तृभिः श्रीं ह्रीं श्रीं ॐ स्वाहा ॐ श्रीं ह्रीं श्रीं मुक्तानि तेन चास्त्राणि दिव्यानि परमेश्वरी भवज्जलेलयैवोग्रहं चारोच्चारणादिभिः श्रीं ह्रीं श्रीं ॐ स्वाहा ॐ श्रीं ह्रीं श्रीं ततः शरशतैर्देवी माच्छादयतसोऽसुरः सापि नत्कुपिता देवी धनुश्चिच्छेदकेशुभे श्रीं ह्रीं श्रीं ॐ स्वाहा ॐ श्रीं ह्रीं श्रीं छिन्ने धनुषिदैत्येन्द्रस्तथा शक्तिमधातुरे चिच्चेद देवी चक्रेण तामप्यस्य करे स्थिता श्रीं ह्रीं श्रीं ॐ स्वाहा ॐ श्रीं ह्रीं श्रीं ततः खड्गमुपादाय शतचन्द्रं च भागवत अभ्यधावतसारे दैत्यानामभिवेश्वरः श्रीं ह्रीं श्रीं ॐ स्वाहा ॐ श्रीं ह्रीं श्रीं तस्या पतत एकाशखड्गं चिच्छेदचण्डिका दलमुक्तैश्चितैर्बाणैः चर्मचार्ककरामलो श्रीं ह्रीं श्रीं ॐ स्वाहा ॐ श्रीं ह्रीं श्रीं हताश्वस्वपदादैत्यश्छन्नधन्वा विशारथे जग्राहमुग्रं घोरमम्बिकानिधनोद्यमः श्रीं ह्रीं श्रीं ॐ स्वाहा श्रीं ह्रीं श्रीं चिच्चेदापततस्तस्य मुद्गरं निशितैः शरैः तदापि सोऽभ्यधावत्तां मुष्टिमुद्यम्य वेगवान् श्रीं ह्रीं श्रीं ॐ स्वाहा ॐ श्रीं ह्रीं श्रीं समष्टिं वादयामास दैत्यपुङ्गवः देव्यास्तं जाति सा देवी तलेनोदस्य ताडयत् श्रीं ह्रीं श्रीं ॐ स्वाहा ॐ श्रीं ह्रीं श्रीं दलप्रहाराभिहतो निपपातमहीतले सदैत्यराजः सहसा पुनरेव ततोत्थितः श्रीं ह्रीं श्रीं ॐ स्वाहा ॐ श्रीं ह्रीं श्रीं उत्पत्य च प्रगृह्योच्चैर्देवीर्गणमास्थितः तत्रापि सा निराधारायुर्भेदेन चण्डिका श्रीं ह्रीं श्रीं ॐ स्वाहा ॐ श्रीं ह्रीं श्रीं नियुद्धं केतदा दैत्यचण्डिका च परस्परो चक्रतुर्प्रथमं सिद्धमनविस्मयकारको श्रीं ह्रीं श्रीं ॐ स्वाहा ॐ श्रीं ह्रीं श्रीं ततो युद्धं सुधिरं कृपालेनाम्बिका सह उपाद्य भावयामास विक्षेपः
मणितले श्रीं ह्रीं श्रीं ॐ स्वाहा ॐ श्रीं ह्रीं श्रीं शक्तिधरणी प्राप्य मुष्टिमुद्यम्य वेगितः अभ्यधावत दुष्टात्मा चण्डिका निधनेच्छया श्रीं ह्रीं श्रीं ॐ स्वाहा ॐ श्रीं ह्रीं श्रीं कमायान्तं ततो देवी सर्वदैत्यजलेश्वरो जगत्यां पादयामास हृद्वा शूलेन वक्षसे श्रीं ह्रीं श्रीं ॐ स्वाहा ॐ श्रीं ह्रीं श्रीं सगदासुपपातोर्यां देवी शूलाग्रविक्षतः चालयन् सकलान् पृथ्वीं सात्विद्वीपां सपर्वता श्रीं ह्रीं श्रीं ॐ स्वाहा ॐ श्रीं ह्रीं श्रीं ततः प्रसन्नमखिलं हते तस्मिन् दुरात्मने जगत्स्वास्थ्यमतीवापनिर्मलं च भवन्नभः श्रीं ह्रीं श्रीं ॐ स्वाहा ॐ श्रीं ह्रीं श्रीं उत्पातमेघास्सोल्काये प्रागासंस्ते समञ्जयुः सरितो मार्गवाहिन्यस्तथा सन्तत्र पातिते श्रीं ह्रीं श्रीं ॐ स्वाहा ॐ श्रीं ह्रीं श्रीं ततो देवगणाः सर्वे हर्षनिर्भरमानसाः बभूवर्णिहते तस्मिन् गन्धर्वा ललितं जगुः श्रीं ह्रीं श्रीं ॐ स्वाहा ॐ श्रीं ह्रीं श्रीं अवातयं तदैवान्येन मृदुश्चाक्षरगणाः वपुः पुण्यास्तथा वाता स्वप्रभो भून्यवाकरः श्रीं ह्रीं श्रीं ॐ स्वाहा ॐ श्रीं ह्रीं श्रीं जज्वलश्चाग्नयः शान्ताः शान्तादिक्षनिरस्वराः श्रीं ह्रीं श्रीं ॐ स्वाहा ॐ नमो देव्यै महादेव्यै शिवायै शरणं नमः नमः प्ररुद्यै भद्रायै प्रणदास्मदा साङ्गायै सपरिवारायै सवाहनायै सायुधायै सशक्तिकायै सिंहवाहनायै त्रिशूलपाशधारिण्यै कौशिकी देव्यै नागवल्लेतरद्वययुधा सकुङ्कुमाक्षरपुष्पे